कोलाहलः मेला मेलायां भवति मेला मेलायां मेला मेलायां कोलाहलः मेलायां भवति प्रकाशः कुत्र भवति कुत्र गच्छति कुत्र उपविशति एवं रीत्या वाक्यानि वदन्तु भवन्तः यो चित्र हेरेर कोलाहलः मेलायां भवति प्रकाशः दीपे भवति एवं रीत्या वदन्ति वा वाक्यानि सप्तमी रूपाणि कृत्वा यस्मात् जान्छ यस्मा बस्छ इति अर्थे वाक्यानि वदन्तु आकाशे विमानम् आकाशे भवति विमानम् आकाशे भवति विमानं कुत्र भवति विमानम् आकाशे भवति प्रकाशः दीपेन भवति मैं सप्तमी भ्रमर पुष्पमे अभवति भ्रमरः पुष्पे उपविशति अथवा भवति भ्रमरः कुत्र उपविशति पुष्पे उपविशति वदन्तु यत्र पुष्पे भवति तत्र भ्रमरः यत्र पुष्पं भवति तत्र भ्रमरः भवति एवं पंछी वृक्षे भवति पक्षी वृक्षे भवति उपविशति वानरः वृक्षे उपविशति उत्तमम् मनुष्ये मेलायां भवति मनुष्यः मेलायां भवति गच्छति मनुष्यः मेलायां गच्छति मनुष्यः पर्यङ्के उपविशति मनुष्यः पर्यङ्के उपविशति उत्तमम् व्याधिः शरीरे भवति व्याधिः शरीरे भवति व्याधिः जानन्ति रोगः व्याधिः शरीरे भवति उत्तमम् शरीरं व्याधिमम् अस्माकं शास्त्रं गच्छति न विमानम् आकाशे गच्छति हुन्छ गुरु गच्छति पंछी आकाशे गच्छति भवति किमर्थं न वानरः वृक्षः उपविशति वानरः वृक्षे उपविशति पक्षी आकाशे पंक्षी होइन ल पश्यन्तु सम्यक् रूपेण पंक्षी पनि होइन पंक्षी पनि होइन पक्षी वृक्षे उपविशति पक्षी वृक्षे उपविशति पक्षी आकाशे गच्छति पक्षी विधि भनेको के हो विधि भनेको गल्ली वाक्यां प्रयोगं कुर्वन्तु मनुष्यः वीथ्यां गच्छति मनुष्यः कुत्र गच्छति वीथ्यां गच्छति भ्रमरः पुष्पम् उपविशति पुष्पे सप्तमी गरम न है भ्रमरः पुष्पे उपविशति साधु आकाशः नीडः कः नीडे उपविशति नीडः इति जानन्ति विमानं मेलाम् उपविशति एवं भवति वा वाक्यं सार्थकम् अस्ति विमान मेलामा बसियो भन्ने अर्थमा हुँदैन हुन्छ नि हुन त तर विमान मेलामा बस्छ त प्रभु मेलाको नजिकै बस्न सक्छ नि नजिकै मेलायां विमानं बसति इति वाक्य पक्षी नीडे भवति उपविशति नीड भनेको के गुरु नीड भनेको गुड चराको गुड भन्छौँ नि हामी घाँस परालले बनाएको
आङ्ग्लभाषामा नेस्ट इति उच्यते। नेस्ट इति पक्षी नीडे उपविशति। बिथी भनेको के होला गुरुदेव? किं भवति? गल्ली अस्ति यहाँ अपि उक्तवान् आसन् वीथि गल्ली कल्याण बिथि मनुष्य अस्तु वदतु गच्छति कः विथ्यां गच्छति कः विथ्यां भवति कः विथ्यां गच्छति वीथि विथ्यां वदन्तु विथ्यं गच्छति विथे गच्छति विथ्यां विथ्यां गच्छति गच्छति राजधान्यां पढ्या हैन बिगार्नु भएन है अभ्यास गर्नु पर्यो। अस्तु पर्यङ्क मेला आकाश दीप शरीरम सर्वेषां प्रयोगं कृतवन्तः टिप्पणी पुस्तिकायां लिखन्तु। आफ्नो टिप्पणी पुस्तिकामा लेखन कार्यं कृत्वा अभ्यासं कुर्वन्तु। समीचीनं। यो तेस्रो सय्याको सय्या पर्यङ्के उपविशति। शय्या मेलायां भवति इति वक्तुं शक्यते। मेलामा शय्याहरू पनि बेच्न राखेका हुन्छन्। पर्यङ्के भवति। शय्या मेलायां भवति। पर्यङ्क भनेको बेड हैन गुरुजी? पर्यङ्क भनेको खाट बेड, शय्या भनेको पनि खाट बेड है। शय्या भूमितलं दिशो पिवसनं भूमितलम एव बेड साधूनां बेड भूमितलं भवति शय्या साधूनां। वास्तविक साधूनां इदानीं कलियुगे साधूनां तु महान् पर्यङ्कः भवति। साधूनामपि यानानि भवन्ति। किं कुर्मः कलियुगे? अग्रे गच्छामः। नृपाः न सन्ति साधु सर्वे नृपा जातः। नृपाः नृपाणां द्वितीयस्वरूपं साधुवेषे एव युध्यते सम्प्रति। अस्तु एतेषु जलं कुत्र भवति कुत्र न भवति अत्र लिखन्तु। समीचीनम्। एतेषु यीहरूमा यहाँ देखाइयो जति पनि अत्र शब्दाः सन्ति ध्यानेन कुर्वन्तु। समीचीनम्। वाक्यानि वदन्तु लिखन्तु अपि ल। यत् यत् वदन्ति तत् तत् लिखन्तु अपि भवन्तः टिप्पणी पुस्तिकायां। तेन अभ्यासः दृढः भवति। एतेषु भवति एतेषु जलं कुत्र भवति कुत्र न भवति इति लिखन्तु। यथा जलं चषके भवति। चषकः अस्ति खलु? जलं चषके भवति। जलम् अग्नि अग्नौ न भवति। जलं कुत्र भवति कुत्र न भवति वदन्तु लिखन्तु अपि। घटं भवति घटे भवति। वाक्यं पूर्णं। जलं घटे भवति। जलं घटे भवति। लेखनी इति जलं लेखन्यां न भवति। लेखन्यां न भवति। जलं लेखन्यां न भवति। मषि तत्र तत् जलं नास्ति तत् भिन्नम् अस्ति। तत् पिबति वा भवान् मषि? न पातुं शक्नुमः तथापि तत् तरल पदार्थ जाता तरलतायाः अत्र सन्दर्भः नास्ति। जल तत् जलम् इति तत्र पेयं जलं यदस्ति जलं कुपे लेखनीलाई सप्तमीमा चाहिँ सप्तम विभक्तिमा के भन्ने त्यो लेखनी नै भन्ने हो। राजधान्यां विधि विद्यां लेखन्यां। एकदम तपाईहरु अभ्यास कम्ती भएर झुक्किँदै हुनुहुन्छ। दीर्घ ई आएपछि याम भइगयो नि हो। लेखनी लेखन्याम। नदी नद्यां हो। राजधानी राजधान्यां। भगिनी भगिन्यां भगिनीमा हो। एवं रीत्या वदन्तु। जलं कुत्र भवति कुत्र न भवति? जलं कूपे भवति। जलं वस्त्रं न भवति। जलं आकाशे न भवति। मेघे जलं भवति। मेघे जलं भवति।
भवति आकाशे जलं जलं समुद्रे भवति उत्पेटिकायां जलं न भवति जलम् आकाशे न भवति आकाशे न समुद्रे जलं भवति समुद्रे भवति जलं भवति क्रमशः जलं न भवति तडागे जलं भवति उत्पीठिकायां जलं न भवति भवति समुद्रे जलं भवति वाप्यां जलं भवति वा वाप्यां वापी वाप्यं वापी कूप तडागादि वापी कूप तडाग पोखरी इति अर्थः तलाउ पोखरी अहम हिजो पनि मैले भनेको छु तपाईहरुले एकदम वाप्याम वाप्याम जलं भवति द्रोण्यां जलं न भवति एवं द्रोण्यां जलं न भवति जलम भवति नलिका जलं भवति नलिके नलिकायां जलं वाप्यां जलं भवति वाप्यां जलं भवति भूमिः भूमे हरे जलं भवति भूमे भवति वा भूमे अन्तरे भूमौ आयुषः रूपावलिं जानाति भूमौ रूपावली अभ्यासं करोतु सम्यक् अस्मि हरि हरौ हरि हरौ आम हरे हरे तो षष्ठी विभक्तौ खलु सप्तम्यां तु हरौ भूमौ जलं न भवति घटी कावेरी भूमौ भवति जलम घट्यां भवति जलं घट्यां न भवति गुरु घटी भनेको घैला हैन अत्र घट्यां जलं भवति वा घट्यां न भवति जलं भवति चेत् घटी पुनः नष्टा भवति न चलति समय सम्यक रूपेण न दर्शयितुं शक्नोति घटी घडी घण्टो भन्दा के भन्ने रे भाण्डं डुङ्गरो भाण्डं घटः तद् घटः जातः घटे जलं भवति घट्यां जलं न भवति घटः भनेको घडा घटी भनेको घडी स्पष्टम् अस्तु कावेर्यां जलं भवति तत् नदी अस्ति कावेर्यां जलं भवति कावेरी इति नदी विशेषः अस्तु कावेर्यां दधि दधि दधनि इति रूपं भवति दधि शब्दस्य दध्यां जलं भवति दधनि जलं भवति भाण्डे भाण्ड्यं भाण्डं भनेको भाँडो ठुलो भाँडो भाण्डम् इति भाँडो भाण्ड शब्दात् एव भाँडो शब्द नेपाल्याम् अस्ति भाँडो इति भाँडा भाँडो वदन्ति न वा जलं भवति भाण्डे जलं स्थापयन्ति चेत् जलं भवति न स्थापयन्ति चेत् न भवन्ति अस्तु वाक्यानि लिखन्तु समीचीनं कुत्र जलं भवति कुत्र जलं न भवति वाक्यानि लिखन्तु हरियालजी त्यसलाई लेख्नु होला है हजुर गुरु हजुर स्क्रिनशट गर्ने क्रियाकार्यं कुर्वन्तु वाक्यलेखनं कुर्वन्तु अस्तु गुरु अस्तु अर्थं जानन्ति अहम् अग्रे गन्तुम् इच्छामि अहम् अग्रे गच्छामि वा गुरु नलिका नलिका भनेको धारो नलिका भनेको धारो द्रोणी भनेको गुरु द्रोणी द्रोणी बाल्टी द्रोणी बाल्टी वापी वापी भने गुरु के अरे तलाउ पोखरी वापी तराउ पोखरी तडागः पनि वापी अर्थः तडागः वापी पर्यायवाची शब्द अस्ति वापी तडागादि अग्रे अभ्यासं कुर्मः ल कोष्ठकसहाय्येन उदाहरणानुगुणं वाक्यानि रचयन्तु अत्र द्विवचन अभ्यासः विद्यते अत्र ध्यानेन पश्यन्तु पूर्वं यथा स्यूतः स्यूतः शब्द का शब्द
स्युतः स्युतौ स्युताः। सप्तमीमा के हुन्छ? स्युते एकवचनम, स्युतयोः दुईटा झोलामा, स्युतेषु धेरै झोलामा, स्युते झोलामा, पर्यङ्के मञ्चे पूर्वम पठितवन्त किल? पर्यङ्के पर्यङ्कमा, पर्यङ्कयोः दुईटा पर्यङ्कमा, पर्यङ्केषु भने जस्तै अत्र द्विवचनम, स्युतौ स्युतयोः, हस्तौ हस्तयोः दुईटा हातमा, पादौ पादयोः, भवन्तः पादयोः पाद्यं हस्तयोः अर्घ्यं मुखे आचमनीयं वदन्ति न वा? पूजायां पादयोः दुईटै पाउमा पाद्यम, हस्तयोः दुईटै हातमा अर्घ्यम भनेको द्विवचन। कर्णौ कर्णयोः, कर्णौ नेत्रयोः, वाटिके वाटिकयोः, साटिके वस्त्र विशेष महिला धरन्ती देवीजीहरू लाउनुहुन्छ साडी भनेको साटिका साडी है। सञ्चिका सञ्चिके सञ्चिका, पेटिके पेटिकयोः। अस्तु वाक्यानि वदन्ति वा? कन्दुके स्यूतयोः स्तः, कन्दुके स्यूतयोः स्तः। दुईटा कन्दुकम कन्दुके, दुईटा कन्दुक दुईटा फुटबल झोलामा दुईटा झोलामा छन्। एवं वदन्ति वा? कङ्कणम भनेको चुरा, तत्र चित्रपटकोशं पश्यन्तु। कङ्कणे कुत्र स्तः? कङ्कणम उभयोः हस्तयोः कङ्कणं स्तः। नूपुरे नूपुरे कुत्र स्तः? नूपुरे पादयोः स्तः। कर्णाभरणे कुत्र स्तः? कर्णाभरणे कर्णयोः स्तः। अश्रु कुत्र स्तः? नेत्रे कुत्र सन्ति? एवं वक्तव्यम्, अस्ति इति वक्तव्यं, समीचीनम्। अश्रु कुत्र अस्ति? अश्रु नेत्रयोः अस्ति। जनाः कुत्र सन्ति? जनाः वाटिकयोः सन्ति। वाटिकयोः चित्राणि सन्ति। कागदानि कुत्र सन्ति? सञ्चिकयोः सन्ति। अस्तु, आभूषणानि कुत्र सन्ति? पेटिकयोः सन्ति। अस्तु गुरु, कागदानि भनेको के हो? कागजहरू पेपर इति वदन्ति न? सञ्चिका इति कॉपी अस्ति। अस्तु, वाक्यानि वदन्ति वा? किं किं कुत्र कुत्र सन्ति भवतां गृहे? कार्यालये किं किं कुत्र कुत्र सन्ति वदन्ति वा? स्वतन्त्ररूपेण वाक्यरचनां कृत्वा वक्तुं शक्नुवन्ति? वदन्तु इदानीं, वदन्तु। वदन्तु वदन्तु। पात्राणि पाकशालायां सन्ति। पात्राणि पाकशालायां सन्ति। उत्तमम्। अन्यानि वाक्यानि वदामः। विद्यालयं सन्ति। विद्यालयं सन्ति।
उत्तमम्। बालकौ क्रीडस्यु बालकौ बालकाः बालकः क्रीडाङ्गणयोः क्रीडाङ्गणे क्रीडाङ्गणयोः करोतु क्रीडाङ्गणयोः खेलन्ति क्रीडाङ्गणं के अरे गुरु फेरि भन्नु त उच्चारण खेल मैदान अस्ति नै पढे होइन क्रीडाङ्गणयोः खेलन्ति खेलन्ति पुस्तकायाः उत्पीठिकायां सन्ति पुस्तिकाः उत्पीठिकायां सन्ति उत्पीठिकायोः सन्ति उत्पीठिकासु सन्ति समीचीनं उत्तम जति बोल्यो त्यति आउँछ है एकदम लजाउनु भएन अल्छी गर्नु भएन वाक्यानि वदन्तु समीचीनं गुरु पुस्तकः धनं धनस्पतियोः सन्ति धनं धनस्पतयोः सन्ति उत्तमं देवीजी किं वदति पुनः वदतु पुस्तकः वाचनालयस्य सन्ति पुस्तकानि वाचनालये सन्ति उत्तमम् पुस्तकानि वाचनालये सन्ति उत्तमम् उत्तमं वाक्यम् अन्ये वदन्तु पुरुषोत्तम पन्तजी वदति वा स किमपि लिखति वाक्यानि सर विलिख्य विचारं कृत्वा वदति एवं कुर्वन्तु संस्कृतेन चिन्तयन्तु वदन्तु यावत् वदन्ति तावत् आगच्छति भाषा भाषणेन आगच्छति दराजलाई के भन्छ अरे गुरु हजुर दराजलाई कपडा राख्ने दराजहरू निधानिका देवालयो देवमूर्तयं सन्ति देवालये अथवा देवालयोः देवमूर्तयः सन्ति उत्तमम् हस्तयोः स्तः उत्तमं समीचीनं पुस्तकौ निधानिकयोः सन्ति पुस्तकौ स्तः पुस्तकौ निधानिकयोः स्तः उत्तमं पुस्तकानि निधानिकयोः सन्ति समीचीनं परन्तु यसमा निधानिकयोः दुईटै हुन्छ स्तः र सन्ति होइन नि पुस्तकानि भनेपछि चाहिँ सन्ति कुत्र सन्ति निधानिकयोः सन्ति पुस्तकसँग लाग्छ नि त त्यसमा नझुकिनु होला है कुत्र भवति तस्य प्रयोगः आभूषणानि निदानिकं सन्ति पुस्तकानि निधानिकयोः सन्ति अत्र सन्ति इति क्रियापदस्य सम्बन्धः कुत्र अस्ति आभूषणानि निदानिकं सन्ति आभूषणानि निधानिकयोः सन्ति उत्तमम् पुस्तके हुन्न र हजुर पुस्तके निदानिकयो हुन्छ कि पुस्तकानि नै हुन्छ पुस्तकानि सन्ति एकछिन यो निधानिकयोलाई छोडिदिउँ है यसलाई एकछिन हटाउँ पुस्तकानि सन्ति हो सन्तिको सम्बन्ध त पुस्तकानिसँग छ नि त पुस्तकानि कुत्र सन्ति भन्दा चाहिँ निधानिकयोः सन्ति पुस्तकानि निधानिकयोः सन्ति निधानिकामा सन्ति हेर्नु है अब यहाँ नझुकिनु नि यसमा क्रियाको कर्तासँग सम्बन्ध हुन्छ बीचको त निधानिकयो त अधिकरण हो पुस्तकानि क्रिया हो पुस्तकानि कर्ता हो सन्ति क्रिया हो कर्ताको लिङ्ग वचन अनुसार क्रियाको लिङ्ग वचन पुरुष इत्यादि हुन्छ है
तद्विषये पश्चात् ब्रूमः। अग्रे गच्छामः। वाक्यरचनाभ्यासं कुर्मः। अग्रे भाषाभ्यासं कुर्मः। उदाहरणानुगुणं वाक्यानि रचयन्तु। सर्पः कः? सर्पः सर्पः बिलेषु सञ्चरति। सर्प कुत्र सञ्चरति? बिलेषु। बिल भनेको तल जमिनमा दुलो टोड्को हुन्छ नि, प्वाल। के भन्नुहुन्छ हजुरले? दुलो भन्नुहुन्छ कि प्वाल भन्नुहुन्छ कि? दुलो पनि भन्छ। बिलेषु सञ्चरति। बिली भन्छ गुरु हाम्रोतिर। सर्पः कुत्र सञ्चरति? बिलेषु, दुलाहरूमा घुम्दछ। बिलेषु सर्प बिलेषु सञ्चरति। सर्प दुलाहरूमा घुम्दछ। सर्प कुत्र कुत्र सञ्चरति वदन्ति वा? तत्र वाक्यानि सन्ति। सर्पस्य परितः अत्र पश्यन्तु, सर्पं परितः शब्दाः सन्ति। सर्प कुत्र कुत्र सञ्चरति वदन्तु? सर्पः लतेषु सञ्चरति। सर्पः कन्दराः सञ्चरन्ति। कन्दरासु कुत्र सञ्चरति? सर्पः गुल्मेषु सञ्चरति। सर्पः गुल्मासु सञ्चरति। गुल्मेषु सञ्चरति। समीचीनं। सर्पः गिरेषु सञ्चरति। सर्पः गिरेषु। गिरयः गिरयः कीदृशः शब्दः? लता। गिरिः गिरि गिरयः। गिरि शब्द। हरि हरि हरयः। गिरयः भनेपछि के हुने रहेछ? किन भवति? गिरिषु। गिरिषु। सर्पः गिरिषु सञ्चरति। गिरिषु सञ्चरति। गुरु यसमा चाहिँ यो मूर्धन्य सकार अनि दन्ते सकार कुन कुन अवस्थामा लाग्छ? यदि इड प्रत्याहार र कवर्गदेखि पर छ भने स हुन्छ है। अब आदेश प्रत्ययको नियम आयो नि त यहाँ। त्यो प्रश्नको उत्तरमा त पाणिनीयं सूत्रमस्ति आदेश प्रत्ययो इति सूत्रम हो। इडभ्यां परस्य पदान्तस्य सस्य सस्यात् इति। यसले के भन्छ भने इड इ उ रि रि ए ओ ऐ औ रहेको सको दन्ते सको मूर्धन्य स हुन्छ। ल वदन्तु। ल भनेपछि के हुने भयो त? समा यहाँ ध्यान दियौँ है। ल ल हाम्रो हेर्नु गिरिसुमा के हुने भयो त? गिरिसु इ भयो नि त। गिरीमा इदेखि पर छ। अब हामी जाउँ गुहासु। किं भवति? नास्ति। अब तरुषु किं भवति? अस्ति तत्र अस्ति उ पर्यन्तं। लता
लतासु लतासु ल अस्ति तत्र एकस्मात् कारणं लतासु एवं प्रकारेण समीचीनम् आं गुरु। ल अस्तु वदन्तु वाक्यानि वदन्तु कुत्र कुत्र सर्पः कुत्र कुत्र सञ्चरति पूर्णवाक्यानि वदन्तु। गुरु इकारमा के हुन्छ इकारमा बिलानी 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 एबिलेसु विलानी विलम्बिले विलानी सर्प कुत्र सन्ति विलेषु सञ्चरति तत् प्रथमं वाक्यम् उदाहरणवाक्यम् एव तदस्ति बिल इति नपुंसकलिङ्ग तद्रूपं विलम्बिले विलानी तडागे सञ्चरति। बिले भनेर गीत हजुर बिलेको मिल्ने अर्थ के अरे? पिला शब्दको अर्थ हो पिला भनेको दुलो बिलानी भनेको दुलाहरू विलम्बिले बिलानी पत्रम पत्रे पत्राणि एवं रीत्या। अस्तु अहं वदामि सर्पः बिलेषु सञ्चरति सर्पः गिरिषु सञ्चरति सर्पः कन्दरासु सञ्चरति सर्पः गुल्मेषु सञ्चरति सर्पः गुहासु सञ्चरति सर्पः वल्मीकेषु वल्मीकानि वदन् जानन्ति वल्मीकं किं भवति वल्मीकम् इति धमिराको ढिस्को हो वल्मीकं वल्मीके भवं वाल्मीकं तत्र ऋषि विशेषस्य वल्मीकं भनेको चाहिँ ढिस्को वामा वा लाग्यो नि वाल्मीकि भनेको चाहिँ ऋषि वल्मीकममा भएको हुनाले उहाँलाई भन्यो वाल्मीकि। धमिराको बस्दा चाहिँ धमिराको तरुषु तरवः तरुषु सर्पः तरुषु सञ्चरति सर्पः लतासु लहराहरूमा घुम्दछ रुखहरूमा घुम्दछ एवं प्रकारेण वाक्यरचनां कुर्वन्तु। समीचीनम् अस्तु अस्तु पृथक् अभ्यासं कुर्मः। उदाहरणानुगुणम् एतैः पदैः वाक्यानि रचयन्तु। किञ्चित् विस्तृतवाक्यं विद्यते ध्यानेन पश्यामः। जनाः मध्ये अस्ति जनाः समीचीनं जना इति कर्तृपदं कर्तृपद हाम्रो जनाः हो ल। जनाः आपणेषु उपविशन्ति जनाः मार्गेषु भ्रमन्ति जना मान्छेहरू बजारमा बस्दछन् बाटामा घुम्दछन्। जनाः आपणेषु आपणाः आपणेषु उपविशन्ति जनाः मार्गेषु भ्रमन्ति। यी रूपहरूलाई हजुरहरूले सप्तमी बनाएर वाक्य बनाउने। स्पष्टम्? अस्तु जनाः कुत्र किं किं कुर्वन्ति वदन्ति वा? कुत्र उपविशन्ति कुत्र भ्रमन्ति वदन्तु। जनाः कार्यालयेषु उपविशन्ति जनाः यानेषु उपविशन्ति। द्वितीयं वाक्यं कुत्र भ्रमन्ति कुत्र उपविशन्ति जनाः मानिसहरू कहाँ बस्छन् कहाँ उद्यानेषु महानगरेषु भ्रमन्ति। उद्यानेषु वदन्तु वाक्यानि वदन्तु। पर्यटकस्थलेषु भ्रमन्ति जनाः पर्यटकस्थलेषु भ्रमन्ति महानगरेषु भ्रमन्ति जनाः कुत्र उपविशन्ति जनाः अन्ये अपि वदन्तु। इदानीम् आयुष न वदति। जनाः गृहेषु उपविशन्ति जनाः सभेषु उपविशन्ति जनाः गोष्ठेषु उपविशन्ति। गो एवं वा गोष्ठीषु सभासु
सभासु अस्तु जनाः गोष्ठीषु उपविशन्ति उत्तमम् जनाः जना यानानि सु उपविशन्ति जनाः यानेषु उपविशन्ति उत्तमं देवीजी उक्तवती पुनः द्वितीयं वाक्यमपि वदतु मार्ग भ्रमन्ति जनाः प्रदर्शनेषु भ्रमन्ति जनाः प्रदर्शनीषु भ्रमन्ति स्थलेषु भ्रमन्ति जनाः महानगरेषु भ्रमन्ति उत्तमम् प्रदर्शनेषु हुन्छ गुरुदेव प्रदर्शनेषु भवति प्रदर्शनीषु भ्रमन्ति जनाः सभासु उपविशन्ति जनाः वृक्षेषु भ्रमन्ति जनाः वृक्षेषु भ्रमन्ति समीचीनं वीथ्येषु वा वीथीषु जनाः वीथीषु भ्रमन्ति मान्छे गल्लीहरूमा घुम्दछन् वीथीषु भ्रमन्ति परन्तु वाक्यानि गुरुजी मलाई एकचोटि यानेषु उपविशन्ति जनाः महानगरेषु भ्रमन्ति जनाः महानगरेषु भ्रमन्ति जना मान्छेहरू महानगरहरूमा घुम्दछन् उत्तमम् किं वदति महोदय सप्तमीको जुन त्यो रूपको पेज छ नि गुरुजी एकचोटि मलाई त्यो देखाइदिनुहुन्छ कि भनेर म एब्सेन्ट भएको थिएँ मलाई एकदमै अप्ठ्यारो भयो मैले बुझिनँ धेरै कुराहरू कुरा त बुझेँ तर मलाई नलेज तर त्यसको भ्यू पाउनलाई चाहिँ हामीले माथि त्यो रूप चाहियो नि त रूपै भएन मलाई हो यही होला यो हो भने म अलिकति यसलाई एकचोटि स्क्रिनसट गर्नु त हजुरले ल गर्नु ल यहाँदेखि गरौँ यो गरौँ त एउटा भयो गुरुजी गरौँ तत्पश्चात एतत् करोतु नाम गरौँ एतत् करोतु यो यतावत करोतु यी अभ्यासहरू गर्ने है यी अभ्यासहरू गर्नु होला है अस्तु द्रष्टव्यम् अस्तु एतत् कृतवन्तः खलु अग्रे गच्छामः वाक्यानि उक्तवन्तः जनाः आपणेषु उपविशन्ति जनाः मार्गेषु भ्रमन्ति जनाः कार्यालयेषु जनाः कार्यालयेषु उपविशन्ति उद्याने जनाः उद्यानेषु भ्रमन्ति कार्यालयमा बस्छन् बगैँचामा घुम्छन् भनेको नि जनाः यानेषु उपविशन्ति जनाः पर्यटनस्थलेषु भ्रमन्ति पर्यटनस्थलमा घुम्छन् जनाः गृहेषु उपविशन्ति जनाः महानगरेषु भ्रमन्ति जनाः सभासु उपविशन्ति कुत्र उपविशन्ति सभासु उपविशन्ति जनाः वीथीषु भ्रमन्ति जनाः गोष्ठीषु उपविशन्ति जनाः प्रदर्शनीषु भ्रमन्ति एवं रीत्या वाक्यलेखनं कुर्वन्तु गृहकार्यं समीचीनम् अग्रे अभ्यासं कुर्मः प्रशस्त अभ्यासं कुर्मः भवान् समग्रे भारते भ्रमणं कृतवान् इति चिन्तयतु तपाईं भारत भ्रमणमा जानुभयो मथुरा काशी वृन्दावन हरिद्वार चारधाम सर्वत्र भवान् गतवान् इति चिन्तयतु समीचीनम् किं कुत्र दृष्टवान् इति 20 वाक्यानि लिखन्तु अथवा महिला चेत् दृष्टवती इति लिखतु त्यो दृष्टवान् र दृष्टवती दुईटा आयो नि दृष्टवान् देख्नुभयो
दृष्टवती स्त्रीलिङ्गमा देख्नुभयो ल। दृष्टवान भवान दृष्टवान तपाईँले देख्नुभयो, भवती दृष्टवती तपाईँले देख्नुभयो स्त्रीलिङ्गमा ल। महिला चेत् दृष्टवती इति लिखन्तु। भारतं भ्रमणं भवन्तः गच्छन्ति गतवन्तः किं किं दृष्टवन्तः, भवान् किं दृष्टवान्, तपाईँले के देख्नुभयो, भवती किं दृष्टवान् देख्नुभयो इति वदन्तु। अहं देहल्यां संसद भवनं दृष्टवान्, देहल्यां दिल्लीमा मैले दिल्लीमा भवन देखेँ, दृष्टवान् भनेको देखेँ ल। अस्तु कुत्र कुत्र किं किं दृष्टवान् वदन्ति वा लिखन्ति अथवा वदन्ति, इदानीं वदन्तु क्रमेण। देहल्याहं गान्धी समाधि, गान्धी कसरी भन्ने, समीचीनं, गान्धी समाधिं दृष्टवती। अहं देहल्यां गान्धी समाधिस्थलं दृष्टवती। उत्तमम्। इन्द्रवर्य किं दृष्टवान्? अहं देहल्या गान्धी समाधिस्थलं दृष्टवान्। देहल्यां वृन्दावने किं दृष्टवान्, हरिद्वारे किं दृष्टवान्, अयोध्यायां किं दृष्टवान्, काश्यां किं दृष्टवान् वदन्ति वा भिन्न भिन्न स्थानानाम्? अहं काश्यां संस्कृत विश्वविद्यालयं दृष्टवान्। उत्तमं। महेन्द्रवर्यः काश्यां संस्कृत विश्वविद्यालयं दृष्टवान्। उत्तमम्। अहं वृन्दावने सन्ते दृष्टवती। वृन्दावने किं दृष्टवती? सन्ते साधवः वा? साधव। वृन्दावने साधून् दृष्टवती इति वदतु। अस्तु। अहं बनारसे मणिकर्णिका घाटं दृष्टवान्। भवान् बनारसे वाराणस्यां मणिकर्णिका घाटं दृष्टवान्। उत्तमम्। अहं बोधगया दृष्टवान्। भवती बोधगयायां किं दृष्टवती? बोधगयामा के देख्नुभयो? अस्मि पाण्डे। बोधगयायां किं दृष्टवती? अथवा वृन्दावने किं दृष्टवती? अस्मि वदतु। वृन्दावने किं दृष्टवती? बांके बिहारी दृष्टवती वा? प्रेम मंदिरं दृष्टवती वा? कांच मंदिरं दृष्टवती वा? इस्कॉन मंदिर। अहं मायापुरे कृष्ण मंदिरं दृष्टवान्। अहं बोधगयां बुद्ध ज्ञान स्थलं दृष्टवान्। अहं बोधगयायाम्। उत्तमम्। अहं बॉर्डर लगे मंदिरं सीमा बॉर्डर इति सीमा। पंजाबे अहं पाकिस्तान भारतस्य सीमा दृष्टवान्। पाकिस्तान भारतयोः सीमा दृष्टवान्। अहं वृन्दावने निधिवने दृष्टवती। अहं वृन्दावने निधिवनं दृष्टवती। अस्तु उत्तमम्। अन्ये वदन्तु। हरिद्वारे न दृष्टवन्तः वा? हरिद्वारं न गतवन्तः भवन्तः? हरिद्वारे किमपि नास्ति? उज्जयिनी। अस्तु। भारतं भवन्तः न गच्छन्ति। नेपाले किं किं दृष्टवन्तः वदन्तु। काष्ठमण्डपे किं किं दृष्टवन्तः? पोखरायां मुक्तिनाथ मन्दिरस्य दृष्टवान्। मुक्तिनाथे हिमालयं दृष्टवान्। पोखरा नगरे हेवतालं दृष्टवान्। अहं बन्दीपुरे सिद्धगुफा दृष्टवान्। सः बन्दीपुरे सिद्धगुफां दृष्टवान्। उत्तमम्।
अहम जनकपुर धामम दृष्टवान्। किं दृष्टवान्? अरियाल महोदय जनकपुरे जानकी मन्दिरं दृष्टवान्। अहं जनकपुरे जानकी मन्दिरं दृष्टवान्। अहं पोखरायाः गुप्तेश्वर मन्दिरं दृष्टवती। अहं पोखरायां गुप्तेश्वर मन्दिरं दृष्टवती। उत्तमम्। अहम नेपालगञ्जे बागेश्वरी मन्दिरं दृष्टवान्। उत्तमम्। नेपालगञ्जे बागेश्वर मन्दिरं दृष्टवान्। अस्तु काष्ठमण्डपे किं कर्णाली प्रदेश कर्णाली पुल दृष्टवान्। भवन्तः देवघट्टं कृतवन्तः सन्ति वा? अहं कालीमुण्डकस्य शालिग्रामे दृष्टवान्। अहम गजेन्द्र मोक्ष दिव्य धाम दृष्टवान्। समीपे कंकाली मंदिर दृष्टवान्। अहम त्रिवेणी धामं दृष्टवान्। पशुपतिनाथ धामं दृष्टवान्। अहम काष्ठमण्डपे पशुपति मन्दिरं दृष्टवती। उत्तमम्। अहम शिलासेतुवेणी धामं दृष्टवान्। कुत्र दृष्टवान्? अहम कान्तिपुरे सेतुवेणी शम्भुनाथं दृष्टवान्। त्यो 3 जिल्लाको संगम भन्दा के भन्नु पर्यो गुरु? त्रयाणां जनपदानां संगमः। त्रयाणां जनपदानां संगमः। फेरि एकचोटि भनिदिनु पर्यो गुरु। जनपद भनेको जिल्ला है। त्रयाणां देवनाथायः गङ्गाय संगमं दृष्टवान्। त्रिवेणी भनेको के गुरु? त्रिवेणी भनेको त्रयाणां नदीनां समूहः। नदी त्रिवेणी। अहम कालीगण्डके नद्यां शालिग्राम शिला दृष्टवान्। उत्तमम्। अहं नववादने दृष्टवान्। कः समयः? नववादनं वा? समय जातः। एकः अभ्यासः अस्ति। श्वः अभ्यासं करिष्यन्ति वा? अस्तु। उपपदविभक्तयः सन्ति, तेषाम् अभ्यासं श्वः कुर्मः। अस्तु। अद्य वयं प्राचितं पठामः। सर्वे भवन्तु पूर्वमेव पठितवन्तः। गुरु मैले त्यो औसानी मन्त्र भनेको थिएँ नि, मैले त्यो दिनमा क्लास लिन पाएन कि ट्राभल गर्नुपर्ने भएर त्यो सर्वे लिखन्तु भगवद्गीताया ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्माहुतं ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं। ब्रह्मैव तेन गन्तव्यं। ब्रह्मैव तेन गन्तव्यं। ब्रह्मकर्म समाधिना। ब्रह्मार्पणं ब्रह्महविः ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं। ब्रह्मकर्म समाधिना। ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं। ब्रह्मकर्म समाधिना।
वदन्तु ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिनः। भगवद्गीतायां ब्रह्मार्पणं ब्रह्म हविः ब्रह्ममाग्नौ ब्रह्मणाहुतं ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। हुतम हो कि कस्तो हो त्यो? हुतम हो त्यो मुनि रातो रातोले देखिएन तिष्ठन्त चिन्ता मास्तु। अर्को त्यो अनम्रमा रसम विष्णु भन्ने पनि त्यही उ नै हो होइन र? अहम ब्रह्मा रसो विष्णु भोक्ता देवो महेश। यस्ता कति छ त्यो भगवत गीताको चाहिँ मेन हो के मुख्य प्रामाणिक। यो हामीले खाना खाँदा भन्ने चाहिँ यही हो गुरु। ब्रह्मा इदानीं दृश्यते मुख्य ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। चतुर्थोऽध्यायः चतुर्विंशतिः श्लोकः। भाषार्थः कः? भाषार्थं ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म कर्म समाधिना। अत्र यत् समर्पण साधनं वर्तते तद् ब्रह्म। अत्र यत् समर्पण साधनं अस्ति तत् ब्रह्म एव। यहाँ जे चढाउने चिज छ समर्पण साधनम अस्ति तद् ब्रह्म एव, त्यो ब्रह्म नै हो। स्पष्टम। यह अग्निः तत् ब्रह्म एव। अग्निः अपि के अस्ति ब्रह्म एव अस्ति। यः यजमानः सः अपि ब्रह्म एव अस्ति। सर्वं ब्रह्ममयं भवति। सर्वं ब्रह्ममयः यत्तेन भूतं किल तत् ब्रह्म ब्रह्ममयम् अस्ति। ब्रह्ममयम् अस्ति। सर्वं खलु इदं ब्रह्म। सबै यो केवल ब्रह्म मात्र हो। संसार तो केवल ब्रह्म मात्र हो, वस्तुतः ब्रह्म कुत्र स्म यदा सर्वत्र ब्रह्म सर्वकालम् इदं ब्रह्म अस्ति चेत्। भवान् अज्ञानान्धकारे मायान्तरे भवान् मायायाम् अस्ति। यदा मायायाः मुक्तः भवति तदा ब्रह्मणि एव भवति। भवान् निद्रायाम् अस्ति। यदा निद्रातः जागरितः भवति तदा ब्रह्मणि एव भवति। अहं ब्रह्मास्मि इति वक्तुं शक्नुमः। यः वक्तुं शक्यते, यः जागरितः अस्ति तस्य। यथा बालकः खलु मातुः पङ्के भवति निद्रायां।
आमाकै काखमा निधाएको बालकले सपनामा जङ्गलमा घुम्दै गरेको देख्छ। तद्वत् जीवः ब्रह्मणि एव अस्ति, तथापि निद्राको कारणले गर्दा अहम सुखी, अहम दुखी, अहम रोगी न वा अहम पण्डितः, अहम मूर्खः, अहम अध्यक्षः, अहम सचिवः, अहम क्षुद्रः, अहम विशिष्टः इत्यादि अभिमानं भवति अज्ञानेन, अज्ञानको कारणले गर्दा। र म जे खान्छु जे चढाउँछु सबै ब्रह्ममय हो हे प्रभु, सारा ब्रह्ममय हो इति तात्पर्य। मरियालजी अस्तु, सब ब्रह्ममय हो, ब्रह्ममय हो इति कुर्मः। अस्तु, ब्रह्माणपं अभिको पछाडि विसर्ग छ नि गुरु, विसर्ग विसर्ग नहुनु भने ल हुन्छ त्यहाँ। विसर्ग नहुनु भने तपाईँलाई सजिलोको लागि विसर्ग नहुनु हो भने कस्तो हुन्छ भने त्यहाँ हेरिराख्नु है, जोडिन्छ अनि यसको माथि ब्रह्मार्पणं ब्रह्म हविः अथवा हविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना ब्रह्मार्पणं ब्रह्महवि ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। ब्रह्मार्पणं ब्रह्महवि ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। यो मन्त्र चाहिँ कति बेला भन्ने, यो श्लोक चाहिँ गुरु? भात खानुभन्दा अगाडि हुन्छ। भन्न मिल्छ, भोजन गर्ने बेलामा अहम वदामि कर्म समाधिना। ब्रह्म ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। ब्रह्मार्पणं ब्रह्म हविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। भगवत गीताको हामीले व्याख्यान पनि गरेका छौँ, युट्युबमा गएर सुन्न सक्नुहुनेछ है। तत्र कतिपय कक्षाः तत्र सन्ति, पुनः अन्य कक्षाः क्रमशः आगच्छन्ति, सम्यक् विवेचनं विद्यते, शृण्वन्तु। अस्तु, वदन्तु इदानीं। ब्रह्मार्पणं ब्रह्महवि ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। ब्रह्मार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। गुरु हजुर,
सर यो सबै ब्रह्मा हो भन्नुभयो सरले, मैले यो ब्रह्मा भनेको बुझिनँ सर, यो ब्रह्मा भनेको के हो सर? बुझ्नु भएन। सबै प्रकृति, सबै माटो हो भनेको बुझ्नुभयो? सबै माटै हुन् भनेको बुझ्नुहुन्छ? हजुर बुझे सर। हो त्यही भनेको। त्यसको कारण भगवान पर्दैन सर यसमा, माटो र प्रकृति मात्रै पर्छ सर? अहिले हाललाई त्यति नै बुझौँ न। अब त्यो चलाएपछि त्यसले भगवत गीता चलाउन माग्छ, फेरि उपनिषद चलाउन माग्छ होइन। सबै माटो हो भने जस्तै सबै सत्य हो, सबै ब्रह्म हो भनेको हो। गुरुजी मलाई के भन्न मन लाग्यो यसमा अलिकति भन्नु संक्षिप्तमा। जाग्रत अवस्था अपि स्वप्न एव अस्ति तसर्थ एक ब्रह्म मात्र सत्यम भवति। तद्ब्रह्म अहम अस्मि एतत् ज्ञानं खलु परमार्थ सत्यम अस्ति। ब्रह्म सत्य जगत मिथ्या जीवो ब्रह्मैव नापरः। अद्वैत चिन्तनं किञ्चित् पठितवान् विद्यते। अस्तु अस्तु, उत्तमः छात्रः अस्ति। भगवद्गीतां पाठयिष्यामः। अस्तु उत्तमम्। यदि सर्वफलविदं ब्रह्म अस्ति चेत् तदा तत्र पाप पुण्य इति किमपि न भवतु। कस्य कृते न भवति? किमपि न भवति इति कस्य कृते? जीवकृते किमर्थं तत्र पाप पुण्य जायमानः? यदि सर्वत्र फलविदं ब्रह्म जायते तत्र जीवकृते पाप पुण्यं न भवितुम्। गुरुजी अहम जीव अस्मि इति अज्ञान अस्ति। अस्तु, एतद् विषये पश्चात् भगवद्गीतायाः कक्षायां परिचर्चां कुर्मः। पश्चात् समीचीनं विस्तरेण जीवः का अस्ति, ब्रह्म का अस्ति, प्रकृति का अस्ति, माया का अस्ति, एषु विषयेषु वयं विस्तरेण परिचर्चां कुर्मः। अद्य अस्तु एतावत् परिचर्चां कृत्वा किञ्चित् गीताध्ययनं एकं श्लोकं पठितवन्तः। अस्तु, शुभरात्रि। जयतु संस्कृतं, जयतु नेपालदेशः, जयतु प्राणनाथः। राधे राधे। जय श्री राधे। शुभरात्रि। सम्पूर्णमा शुभरात्रि।